प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्रजाः असृजत ताः सृष्टाः सृष्टा इन्द्राग्नि इन्द्राग्नि अप इन्द्राग्नि इन्द्र अग्नि अपागोहताम् अगोहतागुंसः सोऽजायत अजायत् प्रजापतिः प्रजापतिरिन्द्राग्नि प्रजापतिरिति प्रजापतिः इन्द्राग्नि वै इन्द्राग्नि इति इन्द्र अग्नि वै मे प्रजाः प्रजा अप प्रजा इति प्रजाः अपघुक्षताम् अघुक्षतामिति इति सः स एतमैन्द्राग्नम् ऐन्द्राग्नमेकादशकपालम् ऐन्द्राग्नमित्यैन्द्र अग्नम् एकादशकपालमपश्यत् एकादशकपालमित्येकादशकपालम् अपश्यत्तम् तन्निः निरवपत् अवपत्तौ तावस्मै अस्मै प्रजाः प्रजाः प्रजा इति प्रजाः प्रासाधयताम् असाधयतामिन्द्राग्नि इन्द्राग्नि वै इन्द्राग्नि इति इन्द्र अग्नि वा एतस्य प्रजामप प्रजामिति प्रजाम् अपगूहतः गूहतो यः योऽलम् अलम् प्रजायै सन् प्रजाया इति प्रजायै सन् प्रजान्न प्रजामिति प्रजाम् न विन्दते विन्दत ऐन्द्राग्नमेकादशकपालम् ऐन्द्राग्नमित्यैन्द्र अग्नम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् लपेत् प्रजाकामः प्रजाकाम इन्द्राग्नि प्रजाकाम इति प्रजाकामः इन्द्राग्नि एव इन्द्राग्नि इति इन्द्र अग्नि एव स्वेन भागधेयेनेति भागधेयेन उपधावति धावति तौ तावेव अस्मै प्रजामिति प्रजाम् प्रसाधयतः साधयतो विन्दते प्रजामैन्द्राग्नम् प्रजामिति प्रजाम् ऐन्द्राग्नमेकादशकपालम्
ऐन्द्राग्नमित्यैन्द्र अग्नम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् तपेत् स्पर्धमानः स्पर्धमानः क्षेत्रे क्षेत्रे वा सजातेषु सजातेषु वा सजातेष्विति सजातेषु वेन्द्राग्नि इन्द्राग्नि एव इन्द्राग्नि इतीन्द्र अग्नि एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति ताभ्याम् ताभ्यामेव एवेन्द्रियम् इन्द्रियम् वीर्यम् वीर्यम् भ्रातृव्यस्य भ्रातृव्यस्य वृङ्क्ते वृङ्क्ते विपाप्मनाः पाप्मना भ्रातृव्येण भ्रातृव्येण जयते जयते अपवै वा एतस्मात् एतस्मादिन्द्रियम् इन्द्रियम् वीर्यम् वीर्यम् क्रामति क्रामति यः यः सङ्ग्रामम् सङ्ग्राममुपप्रयाति सङ्ग्राममिति सङ्ग्रामम् उपप्रयात्यैन्द्राग्नम् उपप्रयातीत्युपप्रयाति ऐन्द्राग्नमेकादशकपालम् ऐन्द्राग्नमित्यैन्द्र अग्नम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् वपेत् सङ्ग्रामम् सङ्ग्राममुपप्रयास्यन् सङ्ग्राममिति सङ्ग्रामम् उपप्रयास्यन्निन्द्राग्नि उपप्रयास्यन्नित्युपप्रयास्यन् इन्द्राग्नि एव इन्द्राग्नि इतीन्द्र अग्नि एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति तौ तावेव एवास्मिन् अस्मिन्निन्द्रियम् इन्द्रियम् वीर्यम् वीर्यम् धत्तः धत्तः सः सहेन्द्रियेण इन्द्रियेण वीर्येण वीर्येणोप उपप्रयाति याति जयति जयति तम् तगो सङ्ग्रामम् सङ्ग्रामम् सङ्ग्राममिति सङ्ग्रामम् वै वा एषः एष इन्द्रियेण इन्द्रियेण वीर्येण वीर्येणर्ध्यते वृध्यते यः यः सङ्ग्रामम् सङ्ग्रामम् जयति सङ्ग्राममिति सङ्ग्रामम् जयत्यैन्द्राग्नम् ऐन्द्राग्नमेकादशकपालम् ऐन्द्राग्नमित्यैन्द्र अग्नम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् वपेत् सङ्ग्रामम् सङ्ग्रामम् जित्वा सङ्ग्राममिति सङ्ग्रामम् जित्वेन्द्राग्नि इन्द्राग्नि एव इन्द्राग्नि इतीन्द्र अग्नि एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति तौ तावेव एवास्मिन् अस्मिन्निन्द्रियम् इन्द्रियम् वीर्यम् वीर्यम् धत्तः धत्तो न
इन्द्रियेण इन्द्रियेण वीर्येण वीर्येण विर्ध्यते रध्यते अपवै वा एतस्मात् एतस्मादिन्द्रियम् इन्द्रियम् वीर्यम् वीर्यम् क्रामति क्रामति यः य एति एति जनता जनतामैन्द्राग्नम् ऐन्द्राग्नमेकादशकपालम् ऐन्द्राग्नमित्यैन्द्राग्नम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् भवेज्जनता जनतामेष्यन् एष्यन्निन्द्राग्नि इन्द्राग्नि एव इन्द्राग्नि इतीन्द्र अग्नि एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति तौ तावेव एवास्मिन् अस्मिन्निन्द्रियम् इन्द्रियम् वीर्यम् वीर्यम् धत्तः धत्तः सः सहेन्द्रियेण इन्द्रियेण वीर्येण वीर्येण जनता जनतामेति येति पौष्णम् पौष्णम् चरुम् चरुमनो अनुनिः निर्वपेत् वपेत् पूषा पूषा वै वा इन्द्रियस्य इन्द्रियस्य वीर्यस्य वीर्यस्यानुप्रदाता अनुप्रदाता भूषणम् अनुप्रदातेत्यनुप्रदाता भूषणमेव एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवास्मै अस्मादिन्द्रियम् इन्द्रियम् वीर्यम् वीर्यमनो प्रयच्छति यच्छति क्षैत्रपद्यम् क्षैत्रपद्यम् चरुम् क्षैत्रपद्यमिति क्षैत्रपद्यम् चरुन्निः निर्वपेत् वपेत् जनता जनतामागत्य आगत्येयम् आगत्येत्यागत्य इयम् वै वै क्षेत्रस्य क्षेत्रस्य पतिः पतिरस्याम् अस्यामेव एव प्रतिष्ठति तिष्ठत्यैन्द्राग्नम् ऐन्द्राग्नमेकादशकपालम् ऐन्द्राग्नमित्यैन्द्र अग्नम् एकादशकपालमुपरिष्टात् एकादशकपालमित्येकादशकपालम् उपरिष्टान्निः निर्वपेत् वपेदस्याम् अस्यामेव एव प्रतिष्ठाय प्रतिष्ठायेन्द्रियम् प्रतिष्ठायेति प्रतिष्ठाय इन्द्रियम् वीर्यम् वीर्यमुपरिष्टात् उपरिष्टादात्मन् आत्मन् धत्ते धत्तगिति धत्ते अग्नये पथिकृते पथिकृते पुरोडाशम् पथिकृतगिति पथीकृते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्यः यो दर्शपूर्णमासयाजी दर्शपूर्णमासयाजी सन् दर्शपूर्णमासयाजीति दर्शपूर्णमासयाजी सन्नमावास्याम् अमावास्याम् वा अमावास्यामित्यमावास्याम् वा पौर्णमासीम् पौर्णमासीम् वा पौर्णमासीमिति पौर्णमासीम् प्रतिपादयेत् प्रतिपादयेत् पथः प्रतिपादयेदित्यतिपादयेत् पथो वै वा एषः एषोधि
अध्यपथेन अपथेनैति हेलियः यो दर्शपूर्णमासयाजी दर्शपूर्णमासयाजी सन् दर्शपूर्णमासयाजीति दर्शपूर्णमासयाजी सन्नमावास्याम् अमावास्याम् वा अमावास्यामित्यमावास्याम् वा पौर्णमासीम् पौर्णमासीम् वा पौर्णमासीमिति पौर्णमासीम् वातिपादयति अधिपादयत्यग्निम् अधिपादयतीत्यतिपादयति अग्निमेव एव पथिकृतम् पथिकृतज्ञस्वेन पथिकृतमिति पथिकृतम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनम् येनमपथात् अपथात् पन्थाम् पन्थामपि अपि नयति नयत्यनद्वान् अनद्वान् दक्षिणा दक्षिणा वहीः एषः एष समृद्ध्यै समृद्ध्या अग्नये समृद्ध्या इति समृद्ध्यैः अग्नये व्रतपतये व्रतपतये पुरोडाशम् व्रतपतय इति व्रतपतये पुरोडाशमष्टाकपालम् अष्टाकपालन्निहीम् अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्यः य आहिताग्निः आहिताग्निः सन् आहिताग्निरित्याहित अग्निः सन्नव्रत्यम् अव्रत्यमिव इव चरेत् चरेदग्निम् अग्निमेव एव व्रतपतिम् व्रतपतिग्स्वेन व्रतपतिमिति व्रतपतिम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनम् एनम् व्रतम् व्रतमा आलम्भयति लम्भयति व्रत्यः व्रत्यो भवति भवत्यग्नये अग्नये रक्षोघ्ने रक्षोघ्ने पुरोडाशम् रक्षोघ्न इति रक्षःघ्ने पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्यम् यगो रक्षागुंसि रक्षागुंसि सचेरन् अग्निम् अग्निमेव एव रक्षोहणम् रक्षोहणग्स्वेन रक्षोहणमिति रक्षःहनम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवास्मात् अस्मात् रक्षागुंसि रक्षागस्य अपहन्ति हन्ति निशितायाम् निशितायान्निः निशितायामिति निशितायाम् निर्वपेत् वपेन्निशितायाम् निशितायागुंहि निशितायामिति निशितायाम् हि रक्षागुंसि रक्षागुंसि प्रेरते प्रेरते सम्प्रेरणानि प्रेरत इति प्रीरते सम्प्रेरणान्येव सम्प्रेरणानीति सम्प्रेरणानि एवैनानि येनानि हन्ति हन्ति परिश्रिते परिश्रिते याजयेत् परिश्रित इति परिश्रिते याजयेत् रक्षसा रक्षसामनन्ववचाराय अनन्ववचाराय रक्षोघ्नी अनन्ववचारायेत्यननो अवचाराय रक्षोघ्नीयाज्यानुवाक्ये रक्षोघ्नी इति रक्षःघ्नी याज्यानुवाक्ये भवतः याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतो रक्षसा रक्षसा कृस्तृत्यै स्मृत्या अग्नये अग्नये रुद्रवते
रुद्रवते पुरोडाशम् रुद्रवत इति रुद्रवतेः पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेदभिचरन् अभिचरन्नेषा अभिचरन्नित्यभिचरन् एषा वै वा अस्य घोरा घोरा तनोः तनोर्यत् यद्रुद्रः रुद्रस्तस्मै तस्मा एवैनम् एनमा आवृश्चति पृच्छति ताजकार्तिम् आर्तिमा आर्च्छति पृच्छत्यग्नये अग्नये सुरभिमते पुरोडाशम् सुरभिमत इति सुरभिमते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्यस्य यस्य गावः गावो वा पुरुषाः पुरुषा वा प्रमीयेरण्यः प्रमीयेरन्निति प्रमीयेरन् यो वा बिभीयादेषा वै वा अस्य भेषज्या तनोः तनोर्यत् यत्सुरभिमती तया सुरभिमतीति सुरभिमती तयैव एवास्मै भेषजम् करोति सुरभिमते भवति सुरभिमत इति सुरभिमते भवति पूतिगन्धस्यापहत्यै पूतिगन्धस्येति पूतिगन्धस्य अपहत्या अग्नये अपहत्या इत्यपहत्यै अग्नये क्षामवते पुरोडाशम् क्षामवत इति क्षामवते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेत् संग्रामे संयत्ते संग्राम इति संग्रामे संयत्ते भागधेयेन संयत्त इति संयत्ते भागधेयेनैव भागधेयेनेति भागधेयेन एवैनम् एनगो शमयित्वा परानभिनिः निर्दिशति यमवरेषाम् विद्यन्ति जीवति सः स यम् परेषाम् प्रसः समीयते जयति तम् तगो संग्राममिति संग्रामम् अभिवै वा एष एतानुच्यति येषाम् पूर्वापरा अन्वञ्चः पूर्वापराः अन्वञ्चः प्रमीयन्ते पुरुषाहुतिः प्रमीयन्त इति प्रमीयन्ते पुरुषाहुतिरिति पुरुष आहुतिः ह्यस्य अस्य प्रियतमाग्नये प्रियतमेति प्रियतमाः अग्नये क्षामवते पुरोडाशम् क्षामवत इति क्षामवते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् भागधेयेनैव भागधेयेनेति भागधेयेन एवैनम् एनगो शमयति येषाम् पुरायुषः आयुषोपरः अपरः प्रमीयते अभिवै वा
एष एतस्य गृहानुच्यति उच्यति यस्य गृहान् दहत्यग्नये क्षामवते पुरोडाशम् क्षामवत इति क्षामवते पुरोडाशमष्टाकपालम् अष्टाकपालमित्यष्टाकपालम् निर्वपेत् भागधेयेनैव भागधेयेनेति भागधेयेन एवैनम् येन गो शमयति नास्य अस्यापरम् गृहान् दहतीति दहति अग्नये कामाय पुरोडाशमष्टाकपालम् अष्टाकपालमित्यष्टाकपालम् निर्वपेत् अपेद्यम् यम् कामो नोपनमेत् उपनमेदित्युपनमेत् अग्निमेव कामद्यस्वेन भागधेयेनेति भागधेयेन उपधावति सः स एवैनम् येनम् कामेन समर्थयति उपैनम् येनम् कामो नमत्यग्नये यविष्ठाय पुरोडाशमष्टाकपालम् अष्टाकपालमित्यष्टाकपालम् निर्वपेत् तपेत् स्पर्धमानः क्षेत्रे वा सजातेषु सजातेष्विति सजातेषु वाग्निमेव यविष्ठग्स्वेन भागधेयेनेति भागधेयेन उपधावति तेनैव एवेन्द्रियम् वीर्यम् भ्रातृव्यस्य युवते विपाप्मना भ्रातृव्येण जयते अग्नये यविष्ठाय पुरोडाशमष्टाकपालम् अष्टाकपालमित्यष्टाकपालम् निर्वपेत् अभिचर्यमाणोऽग्निम् अभिचर्यमान इत्यभिचर्यमाणः अग्निमेव यविष्ठग्स्वेन भागधेयेनेति भागधेयेन उपधावति सः स अस्मात् रक्षागुंसि यवयति नैनम् येनमभिचरन् शृणुतेत्यभिचरन् शृणुतेऽग्नयेः अग्नय आयुष्मते पुरोडाशमष्टाकपालम् अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेभ्यः यः कामयेत सर्वमायुः आयुर्यामिति अग्निमेव आयुष्मन्तग्स्वेन भागधेयेनेति भागधेयेन उपधावति सः स अस्मिन्नायुः आयुर्दधाति सर्वमायुः आयुरेति एत्यग्नये
अग्नये जातवेदसे जातवेदसे पुरोडाशम् जातवेदस इति जातवेदसे पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्भूतिकामः भूतिकामोऽग्निम् भूतिकामयति भूतिकामः अग्निमेव एव जातवेदसम् जातवेदसज्ञस्वेन जातवेदसमिति जातवेदसम् स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनम् भूतिम् गमयति भवति भवत्येव अग्नये रुक्मते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्रुक्कामः रुक्कामोऽग्निम् रुक्काम इति रुक्कामः अग्निमेव रुक्मन्तम् रुक्मन्तग्स्वेन स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवास्मिन् रुचम् दधाति रोचत एवाग्नये तेजस्वते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेत्तेजस्कामः तेजस्कामोऽग्निम् तेजस्काम इति तेजः कामः अग्निमेव तेजस्वन्तग्स्वेन स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स अस्मिन् तेजो दधाति तेजस्व्येव भवति भवत्यग्नये साहन्त्याय पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेत् सीक्षमाणोऽग्निम् अग्निमेव साहन्त्यग्स्वेन स्वेन भागधेयेनेति भागधेयेन उपधावति धावति तेनैव सहतेयम् यगो सीक्षते इति सीक्षते अन्नवते पुरोडाशम् अन्नवत इत्यन्नवतेः पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् यः कामयेतान्नवान् स्याम् अन्नवानित्यन्नवान् स्यामिति अग्निमेव अन्नवन्तग्स्वेन अन्नवन्तमित्यन्नवन्तम् स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एनमन्नवन्तम् अन्नवन्तम् करोति अन्नवन्तमित्यन्नवन्तम् करोत्यन्नवानेव अन्नवानित्यन्नवान् एव भवति अन्नादाय पुरोडाशम् अन्नादायेत्यन्नादाय पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् यः कामयेतान्नादः अन्नादस्या
अन्नाद इत्यन्न अदः स्यामिति इत्यग्निम् अग्निमेव एवान्नादम् अन्नादग्निस्वेन अन्नादमित्यन्न अदम् स्वेन भागधेयेन भागधेयेनोपधावति भागधेयेन उपधावति धावति सः स एवैनम् येनमन्नादम् अन्नादम् करोति अन्नादमित्यन्नादम् करोत्यन्नादः अन्नाद एव अन्नाद इत्यन्नादः एव भवति भवत्यग्नये अग्नयेऽन्नपतये अन्नपतये पुरोडाशम् अन्नपतय इत्यन्नपतये पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेद्यः यः कामयेत कामयेतान्नपतिः अन्नपतिः स्याम् अन्नपतिरित्यन्नपतिः स्यामिति इत्यग्निम् अग्निमेव एवान्नपतिम् अन्नपतिग्स्वेन अन्नपतिरित्यन्नपतिम् स्वेन भागधेयेन भागधेयेनोपधावति भागधेयेन उपधावति धावति सः स एवैनम् एनमन्नपतिम् अन्नपतिम् करोति अन्नपतिमित्यन्नपतिम् करोत्यन्नपतिः अन्नपतिरेव अन्नपतिरित्यन्नपतिः एव भवति भवत्यग्नये अग्नये पवमानाय पुरोडाशम् पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेदग्नये अग्नये पावकायाग्नये अग्नये शुचये योगामयावी यत् योगामयावी विद्योग आमयावी यदग्नये अग्नये पवमानाय निर्वपति प्राणम् निर्वपतीति निवपति प्राणमेव प्राणमिति प्राणम् अस्मिन् तेन दधाति यत् यदग्नये पावकाय वाचमेव अस्मिन् तेन दधाति यत् यदग्नये शुचय आयुरेव अस्मिन् तेन दधात्युत उत यदीतासुर्भवति इतासुरितीतासुः भवति जीवत्येव एतामेव एवनिः निर्वपेत् चक्षुष्कामः चक्षुष्कामो यत् चक्षुष्कामयति चक्षुः कामः यदग्नये पवमानाय निर्वपति प्राणम् निर्वपतीति निवपति प्राणमेव प्राणमिति प्राणम् अस्मिन् तेन दधाति यत् यदग्नये पावकाय वाचमेव अस्मिन् तेन दधाति यत् यदग्नये शुचये चक्षुरेव अस्मिन् तेन दधात्युत उत यद्यन्धः अन्धो भवति प्रैव एव पश्यत्यग्नये पुत्रवते पुरोडाशम् पुत्रवत इति पुत्रवतेः पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेदिन्द्राय पुत्रिणे पुरोडाशमेकादशकपालम् प्रजाकामः एकादशकपालमित्येकादशकपालम्
प्रजाकामोऽग्निः प्रजाकाम इति प्रजाकामः अग्निरेव एवास्मै अस्मै प्रजाम् प्रजनयति प्रजामिति प्रजनयति वृद्धाम् प्रजनयतीति प्रजनयति वृद्धामिन्द्रः इन्द्रः प्रयच्छति यच्छत्यग्नये अग्नये रसवते दक्षीरे रसवत इति रसवते अदक्षीरे चरुम् अदक्षीरगित्यक्षीरे चरुन्निः निर्वपेद्यः यः कामयेत रसवान् स्यात् रसवानिति रसवान् स्यामिति इत्यग्निम् अग्निमेव रसवन्तग्स्वेन रसवन्तमिति रसवन्तम् स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनम् एनको रसवन्तम् करोति रसवन्तमिति रसवन्तम् करोति रसवानिति रसवान् एव भवति भवत्यदक्षीरे अदक्षीरे भवति अदक्षीरगित्यदक्षीरे भवत्याग्नेयी आग्नेयी वै वा एषा अजा साक्षादेव साक्षादिति साक्षात् एव रसमवरुन्धे अग्नये वसुमते पुरोडाशम् वसुमत इति वसुमते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेद्यः यः कामयेत वसुमान् स्यात् वसुमानिति वसुमान् स्यामिति इत्यग्निम् अग्निमेव वसुमन्तग्स्वेन वसुमन्तमिति वसुमन्तम् स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनम् वसुमन्तम् करोति वसुमन्तमिति वसुमन्तम् करोति वसुमानिति वसुमान् एव भवति भवत्यग्नये वाजसृते पुरोडाशम् वाजसृत इति वाजसृते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् संग्रामे संयत्ते संग्राम इति संग्रामे संयत्ते वाजम् संयत्त इति संयत्ते वाजम् वै ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भोगेषु गुहायाम् विश्वमूर्तिषु त्वय्यज्ञस्त्वम् महत्कारस्त्वमिन्द्रस्त्वम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्मत्वम् प्रजापतिः ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरो श्रियः कान्ताय कल्याण निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय
मङ्गलम् हरिः ॐ। नारायणाय